ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः।
ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः।
ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ
ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ
ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ
ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ
ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचेवेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः। ॐ ब्रह्मणे नमः। ॐ
ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्वितिमतः सुरुचे वेन आवयः सुबुधन्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विदः ॐ ब्रह्मणे नमः।